सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सर्वोभ्यो नमो नमः। मम नाम प्रियदर्शिनी साहू। मम अनुकम्पाङ्क 49 वर्तते। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरणवीरपरिसरस्य शिक्षाशास्त्री विद्याशाखायाः प्रथमवर्षे पठनम् अस्मि। सम्प्रति केन्द्रीयसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्री विद्याशाखायाः प्रथम पाठ्यक्रमे द्वितीयः विषयः वर्तते अधिगम आकलनम्। अत्र प्रथम अन्वति मध्ये प्रथम बिंदु भवति संरचनात्मक मूल्यांकनस्य अधिगमश्च। साम्प्रतिक मम मार्गदर्शक वर्तते डॉक्टर अनूप कुमार महोदयः। अहम् अस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। अधिगम व्यवहार परिवर्तन अधिगम व्यवहारे उत्तरोत्तरः संचयस्य प्रक्रिया एव अधिगम। आचरणे एव ज्ञानस्य अभिवृद्धि च व्याप्तिरेक अधिगम। आजीवन प्रचल्यमान प्रक्रिया भवति अधिगम। अधिगमः द्वे भागेन विभक्तः। मूल्याङ्कनं सर्वेषु सोपानेषु अपि मूल्याङ्कनं जायते। आकलनं छात्राणां व्यवहार निरीक्ष्य अनुमान क्रियते। मूल्याङ्कनम् आन्तरिक मूल्याङ्कनम् आकलनं क्रियते। मूल्याङ्कनं छात्राणाम् अस्मिन् स्तरे बोधजातः इति आकलनम्। अधिगमस्य स्तर किञ्चित् जायत इति आकलनं। मानसिक स्तर आकलनं भवति गणितिक तार्किक अपि तु प्रतिशत भवेत्। छात्रागणात् प्राक् पूर्व मूल्याङ्कन व्यवहार क्रियते। छात्रा किञ्चित् प्रतिशतम् आगच्छन्ति इति आकलनम्। अधिगमस्य पूर्वावस्था शिक्षण प्रचलितः। शिक्षणमध्ये आन्तरिके एव मूल्याङ्कनं यदा शिक्षकः प्रश्नं करोति छात्रः उत्तरं ददाति। सामान्यः शिक्षकः अपि करोति तदेव आकलनं। पाठ्ययोजनाः बोधप्रश्नः पुनरावृत्तिः प्रश्न इत्यादि रूपेण भवति। एतद् आकलनं भवति। मूल्याङ्कनं तार्किकीय गणितिकरीत्या सांख्यिकरीत्या एव भवति। मूल्याङ्कनं शिक्षाया सा प्रक्रिया अस्ति यथा एकेन शिक्षकेन छात्रस्य गुणात्मकरीत्या तथा परिमाणात्मकः अधिगमस्य मापनं कर्तुं शक्यते। मूल्याङ्कनं नाम मूल्याङ्कनम् आकलनम् अर्थात् मूल्यानाम् आभ्यन्तर अभ्यास अधिगमस्य ज्ञान जायते अथवा अधिगमस्तरे अनुमानः शक्यते। अर्थात् आकलनं मूल्याङ्कनं ताः प्रक्रिया सम्मिलितः भवति याः छात्रः व्यक्तित्वः विकाससहायिकाः भवति। अधिगम ज्ञानप्राप्तौ शक्नुवन्ति छात्राः कर्तव्यनिष्ठाः भविष्यन्ति। छात्रस्य उपलब्धिनिर्दिष्टविषय आकलनं शक्यते। तदेव अध्यापकस्य प्रतियोगिताः दक्षतायाः च आकलनं कर्तुं शक्यते। अस्य प्रकार विविधेषु बहिषु स्थलेषु दृश्यते यत् एकेन उदाहरणेन एकेन सङ्कलिका वा छात्राणाम् आकलनं क्रियते। पुनः कदाचित् दृश्यते यत् एकेन तादृश यथा अनेक आकलनं कर्तुं शक्यते। अनेक मूल्याङ्कनम् आन्तरिकगुणानां विकास वास्तविकतायाः ज्ञानं दीयते।